शनिवस्त्रपञ्जरकवचम् नीलाम्बरुनीलवपुकिरीटी गृत्रस्थितास्त्रकरो धनुष्मान् चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्याद्वरद प्रशान्तः। ब्रह्मा उवाच शृणु ब्रह्मा च शृणुध्वं ऋषयः सर्वे शनिपीडाहरमहत् कवचं शनिराजस्य सौरैरिदमनुत्तमम् कवचं देवतावासं वजपञ्जरसङ्गकम् शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम्। अथ श्री शनिवज्रपञ्जरकवचम्। ॐ श्री शनैश्चरः पातु फालं मे सूर्यनन्दनः फालं नेत्रे छायात्मजः पातु कर्णौ यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्षः पातु यमभ्राता कुक्षिं पात्वजितस्तथा नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा ऊरू ममान्तकः पातु यमो जानुयुगं तथा पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पला अङ्गोपाङ्गानि सर्वाणि रक्षिन्मे सूर्यनन्दनः। इत्येतत् कवचं दिव्यं पचेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः। वियजन्म द्वितीयस्तु मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः। अष्टमस्तु सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित्। इत्येतत् कवचं दिव्यं सौरेर्यन्निर्मितं पुरा द्वादशाष्टमजन्मस्थदोषान् नाशयते सदा जन्मलग्नस्थितान् दोषान् सर्वान् नाशयते प्रभुः। इति श्री